वैजनाथं च डाकिन्यं हेमशङ्करं सेतुवन्देतु रामेशं नागेशं दारुकावने वाराणस्यं तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं दृष्णे सञ्च हिमालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठन्नरा स्मरेणेनाभिनश्यति या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता तस्यै नमस्तस्यै नमस्तस्यै नमो नमः पवित्राणां परायणे हरे देवी नारायणी नमोस्तुते या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता अमृताभिषेको अस्तु ते अमृताभिषेकः यमुना गोदावरी नर्मदा गंगतनया श्यरमनवते वेदिका वेत्रवते महासुरनदे ख्याता गया गंडके पूर्णा पूर्ण सदा मंगल आवाहित स्वामित देवताभ्यो नमः शुद्धोदक स्नानं समर्पयामि। तुम्हें रामानी जे डिश છે એમાં ભગવાનને ધીમેથી પધરાવે પાછા થાળીમાં નથી તો ભગવાનને લઈ પરમ પવિત્રમ પ્રજાપતિર્યા સહજમ પુરસ્તા आवाहित स्थापित देवताभ्यो नमो नमः प्रत्यक्ष यज्ञोपवीतम अर्पयामि। હવે તમારે चन्दनं दिव्यं गन्धाद्य सुमनोहरं विलेपनं सुर चन्दनं प्रतिगृह्यताम् अक्षचार सुरमाक्ता शोभिता माया निवेदिता माया नीतानि पुष्पाणि फूलार्थं प्रतिगृह्यताम् स्थापित देवताभ्यो परिपुष्पम् अर्पयामि। હવે અબીલ ગુલાલ કુંકુ દ્રવ્ય આપવાના गुलालञ्च सुवाचन्दनमेव च नानाविधे प्रकारेण पूजतां परमेश्वर अविलाति गुलालौ प्रीतिवर्धनौ सिन्दूरे देवताभ्यो नमो नमः नाना परिमल सौभाग्य द्रव्याणि समर्पयामि। भाइयों हाथમાં પાણીની ચમચી ડૂબી રાખે, બહેનો ધીમેથી કાંડા ઉપર હાથ લગાડી રાખે। જયંતિભાઈ સુરેશભાઈ લાવે 10 અગરબત્તી જરૂરી 3 અગરબત્તી અહીંયા રાખે, બાકીની બહાર જવા દો।